ॐ नमः शिवाय। अथ श्री शिवसहस्रनामस्तोत्रम्। ध्यानम्। शान्तं पद्मासनस्थं शशिधरमुकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तं नागं पाशं च घण्टां प्रलयहुतवहं शाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। स्तोत्रम्। ॐ स्थिरस्त्राणु प्रभुर्विर्मः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वकरो भवः जटी चर्मी शिखण्डी च सर्वांग सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभु प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः श्मशानवासी भगवान् खेचरो गोचरोर्दनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेश प्रच्छन्नः सर्वलोक प्रजापतिः महारूपो महाकायो वृषरूपो महायशः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालोऽन्तहितात्मा प्रसादो हयगर्दभिः पवित्रं च महाश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूत आदिरादिकरो निधिः सहस्राक्षो विशालाक्ष सोमो नक्षत्रसाधकः चन्द्रः सूर्यः शनिः केतुर्ग्रहो ग्रहपतिर्वरः अत्रिरत्रान्नमस्कर्ता मृगबाणार्पणो नघः महातपा घोरतपा आदिनो दीनसाधकः संवत्सरकरो मन्त्रः प्रमाणं परमं तपः योगी योज्यो महाबीजो महारेता महाबलः सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलोगणः गणकर्ता गणपतिर्दिग्वासः काम एव च मन्त्रवित् परमो मन्त्रः सर्वभावकरो हरः कमण्डलूधरो धन्वी बाणहस्तः कपालवान् असने सतङ्गी खङ्गी पट्टसी चायुधि महान् स्रुवहस्तः सुरूपश्च तेजस्तेजस्करो निधिः उष्णसी च सुवक्त्रश्च उद्दग्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च श्रीगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजयश्च बहुरूपश्च गन्धधारी कपर्द्यपि ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशासी नभस्थलः त्रिजटीचीरवासाच्च रुद्रः सेनापतिर्विभुः अहश्चरो नक्तश्च रस्तिग्मन्युः सुवर्चसः गजः दैत्यालोका लोकधाता गुणाकरः सिंहशार्दूलरूपश्च आर्धचर्माम्बरावृतः कालयोगी महानादः सर्वकामश्चतुष्पथः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नित्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपः पाशो नित्यो गिरिरुहो नभः सहस्रहस्तो विजयो व्यवसायो हतन्द्रितः अधर्षणोधर्षणात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो मध्यमस्तथा तेजोपहारी बलः मुदितोऽर्थो जितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधो वक्षकर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हर्यस्व सहायः कर्मकालवेत् विष्णुप्रसादितो यज्ञः समुद्रो बडवामुखः हुतासनः सहायश्च प्रशान्तात्मा हुतासनः उग्रतेजा महातेजा जन्यो विजयकालवेत् ज्योतिषामयनं सिद्धि सर्वविग्रह एव च शिखिमुण्डी जटीज्वाली मूर्तिजो मूर्धगो बली वेडवी पडवी ताली हलिकाली कटङ्कटः नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयोगमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः विमोचनः सुसरणो हिरण्यकवचोद्भवः मिड्रजो बलचारी च महेचारी सुतस्तथा सर्वतुर्यनिनादी च सर्वात्योदपरिग्रह व्यालरूपो गुहावासी गुहो माली तरङ्गवेत् त्रिदस्त्रिकालधृक्कर्म सर्वबन्धविमोचनः बन्धनस्त्वसुरेन्द्राणां युधि शत्रुविनाशनः सांख्यप्रसादो दुर्वासः सर्वसाधुनिसेवितः प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवेत् सर्ववासः सर्वचारी दुर्वासः वासवो मरः
हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः लोहिताक्षो महाच्छश्च विजयाक्षो विशारदः संग्रहो निग्रहकर्ता सर्वचिरनिवासनः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपघृत सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च निपाति ह्यवसः खगः रौद्ररूपोऽंशुरादित्यो बहुरश्मिः सुवर्चसी वसुवेगा महावेगा मनोवेगा निशाचरः सर्ववासी श्रियावासी उपदेशकरोकरः मुनिरात्मा निरालोकः सम्भग्रश्च सहस्रदः पक्षी च पक्षरूपश्च अधिदीप्तो विशाम्पतिः उन्मादो मदनः कामो ह्यस्वस्थोऽर्थकरो यशः वामदेवश्च वामश्च प्राग्दक्षीणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थसिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विप्रो मृदुरव्ययः महासेनो विशाखश्च षट्टिभागो गवाम्पतिः वज्रहस्तश्च विस्कम्भी चमुस्तम्भन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवेत् ईशान ईश्वरः कालो निशाचरी पिनाकभृत् निमित्तस्थो निमित्तं च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिङ्ग चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावः बीजाध्यक्षो बीजकर्ता आध्यात्मानुगतो बलः इतिहासः सकल्पश्च गौतमोऽथ निशाकरः दम्भो ह्यदम्भो वैदम्भो वश्यो वश्करः कलिः लोककर्ता पशुपतिर्महाकर्ता हनौषधः अक्षरं परमं ब्रह्म बलवच्छक्र एव च नीतिर्ह्यनीतिः शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणोऽथ त्वमित्रजित् वेदकारो मन्त्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः वृषणः शङ्करो नित्य वर्चस्वी धूमकेतनः नीलस्तथाङ्गलुब्धश्च शोभनो नीरवग्रह स्वस्तिदः स्वस्तिभावश्च भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशाः महाधूर्मा महामात्रो महानेत्रो निशालयः महान्तको महाकर्णो महोष्ठश्च महाहनुः महासानो महाकम्बुर्महाग्रीवः श्मशानभाक् महावक्षा महोरस्को हन्तरात्मा मृगालयः लम्बनो लम्बितोष्ठश्च महामायापयोनिधिः महादन्तो महाद्रष्टो महाजिह्वो महामुखः महानखो महारोमः महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययोगिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकरो वृक्षकेतुर्रनलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अथर्वशीर्षः सामास्य ऋक्सहस्रामितिक्षणः यजुपादभुजो गुह्यः प्रकाशो जङ्गमस्तथा अमोघार्थप्रसादश्च अभिगम्यः सुदर्शनः उपकारः प्रियः सर्वः कनकः काञ्चनच्छविः नाभिर्नन्दिकरो भावः पुष्करस्थपतिः स्थिरः द्वादशसहस्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च भूतवाहनसारथिः भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखस्तथा मृष्ठो ह्यम्बुजालः सुनिश्चलः कपिलः कपीशः शुक्ल आयुश्चैव परोः गन्धर्वो ह्यदितिस्तार्क्ष्यः सुविज्ञेयः सुशारदः परस्वधायुधो देवो ह्यनुकारी सुबान्धवः तुम्बवीडो महाक्रोधः ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुह्यदो हनिलोनलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः
सह यज्ञारिः सह कामारिर्महाद्रष्टो महायुधः बहुधा निन्दितः सर्वः शङ्करः शङ्करोधनः अमरेशो महादेवो विश्वदेवः सुरारिः अहिर्बुद्ध्यो नीलाभश्च चेकितानो हविस्तथा अजयकपाश्च कापाली त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धूर्मकेतुः स्कन्धो वैश्रवणस्तथा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुर्यमा सविता रविः उसङ्गुश्च विधाता च मान्धाता भूतभावनः विभुर्वरणविभावी च सर्वकामगुणावहः पद्मनाभो महागर्भः चन्द्रवक्त्रो नीलोनलः बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेव सुखासक्तः सदसत्सर्वरत्नवेत् कैलासगिरिवासी च हिमवग्दिरिसंश्रयः कुलहारी कुलकर्ता कुलविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो वलुकश्चन्दनक्षदः सारग्रीवो महाजत्रुर्लोकश्च महोषधः सिद्धार्थकारी सिद्धार्थ छन्दो व्याकरणोत्तरः सिंहनाद सिंहदंष्ट सिंहग सिंहवाहनः प्रभावात्मा जगत्काल थालो लोकहितस्तरु सारंगो नवचक्रांग केतुमाली सभावनः भूतालयो भूतपतिर्होमरात्र मनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्वः अमोघः संयतो ह्यस्वो भोजनः प्राणधारणः कृतमानः मतिमान् दक्ष सत्कृतश्च गुणाधिपः गोपाली गोर्पतिर्ग्रामो गोचर्म वसुनो हरिः हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनां प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतुर्महाधानुर्नैकसानुचरश्चलः आवेदनीय आवेशः सर्वगन्धसुखावः तोरणस्तारणो वातः पिरिधिपतिखेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्य आत्मसहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो देवी सुपर्वणः अषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो हरः वपुरा वर्तमानेभ्यो वसुश्रेष्ठो महापथः शिरोहारिविमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः समान्मायो समान्मायस्तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः रत्नप्रभूतो रत्नांगो महार्णवनिपानवेत् मूलं विशालो ह्यमृतो व्यक्तव्यक्तस्तपोनिधिः आरोहणो धीरोहश्च शीतधारी महायशः सेनाकल्पो महाकल्पो योगो योगकरो हरिः युगरूपो महारूपो महानागहनो वधः न्यायनिर्वपणः पादः पण्डितो ह्यचलोपमः बहुमालो महामालः शशिहर्षुलोचनः विस्तारो लवणः कूपस्त्रियुगः सफलोदयः त्रिचलो विषण्णाङ्गो मणिविद्धो जटाधरः बिन्दुर्विसर्गसुमुखः सरः सर्वायुधः सः निवेदनः सुखाजातः सुगन्धारो महाधनुः गन्धपाली च भगवान् उत्थानः सर्वकर्मणां मन्थानो बहुलो वायुः सकलः सर्वलोचनः ततस्तालः करस्थाली ऊर्ध्वसंहननो महान् छत्रं सुछत्रो विख्यातो लोकः सर्वाश्रयः क्रमः मुण्डो विरूपो विक्रोतो दण्डी कुण्डी विकुर्वणः हर्यक्ष कुकुभो वज्री शतजिह्वः सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहु सर्वाङ्गः शरण्य सर्वलोककृत् पवित्रं त्रिगुकुन्मन्त्रः कनिष्ठः कृष्णपिङ्गलः ब्रह्मदण्ड विनिर्माता शतघ्निपाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मी ब्रह्माविद्ब्राह्मणो गतिः अनन्तरूपो नैकात्मा तिग्मतेजः स्वयंभुवः ऊर्ध्वगात्मा पशुपतिर्वातरंहा मनोजवः चन्दनी पद्मनालाग्रः सुरभ्युक्तरो नरः कर्णिकार महास्त्रग्वी नीलमौलिः पिनाकघ्रेत् उमापतिरुमाकान्तो जाह्नवीघृतुमाधवः वरो वराहो वरदो वरेण्यः सुमहास्वनः महाप्रसादो दमनः शत्रुहा श्वेतपिङ्गलः
पीतात्मा परमात्मा च प्रयतात्मा प्रधानघ्रेत् सर्वपापमुखत्रश्चो सर्वसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साध्यर्षिर्वसुरादित्यो विवस्वांसवृतामृतः व्यासः सर्गसुसङ्क्षेपो विस्तरः पर्ययो नरः ऋतुसंवत्सरो मासः पक्षसङ्ख्यासमापनः कलाकाष्ठालवामात्रा मुहूर्ताः छपाषडः विश्वक्षेत्रो प्रजाबीजं लिङ्गमाद्यस्तु निर्गमः सदसद्व्यक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं निर्वाणं ह्लादनश्चैव ब्रह्मलोकः परागतिः देवासुरविनिर्मात्मा देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवातुदेवो देवर्षि देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयो चिन्त्यो देवात्मात्मसम्भवः उद्भित्रिविक्रमो वैद्यो विरजो नीरजोमरः इड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधोग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्री प्रासानां प्रभवो व्ययः गुहः कान्तो निजः सर्गः पवित्रं सर्वपावनः शृङ्गी शृङ्गप्रियो बभ्रो राजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मचर्वसः हावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धभूतार्थो चिन्त्यः सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्म भक्तानां परमागति विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् इति शिवसहस्रनामस्तोत्रम्।